श्रीरुद्रनमकम्। अस्य श्रीरुद्राध्यायप्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता। नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः। ॐ दर्शपूर्णमासात्मने तर्जनीभ्यां नमः। ॐ चातुर्मास्यात्मने मध्यमाभ्यां नमः। ॐ निरूढपशुबन्धात्मने अनामिकाभ्यां नमः। ॐ ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः। ॐ सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः। ॐ अग्निहोत्रात्मने हृदयाय नमः। ॐ दर्शपूर्णमासात्मने शिरसे स्वाहा। ॐ चातुर्मास्यात्मने शिखायै वषट्। ॐ निरूढपशुबन्धात्मने कवचाय हुम्। ॐ ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट्। ॐ सर्वकृत्वात्मने अस्त्राय फट्। ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानम् आपातालनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोकाप्लुतमेकमीसमनिसंहृद्धानुवाकां जपेत्। ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेच्छिवम्। ब्रह्माण्डव्याप्तदेहाभसितहिमरुचाभासमानाभुजङ्घैः कण्ठे कालाक्कपर्धाकलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमाला प्रकटितविभवाः साम्भवा मूर्तिभेदाः। रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा नः प्रयच्छन्तु सौख्यम्। संच मे मयश्च मे प्रियञ्च मेऽनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे प्रसुश्च मे क्षीरं च मे लयश्च मारुतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे सूषा च मे सुदिनं च मे। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यवभूतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषुः शिवतमा शिवं बभूवते धनुः शिवासरभ्या यातवतया नो रुद्रमृडया। याते रुद्रशिवा धनुरघोरा पापकाशिनी तया नस्तनुवा सन्तमया गिरिसन्थाभिचाकसीः। यामिषुं गिरिसन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु माहि गिंसिः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाश्चावदामसि यथा नः सर्वमिज्जगदयक्षगमं सुमना असत्। अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहीगिश्च सर्वां जम्बयत् सर्वाश्च यातु धान्यः। असो यस्त
स्थाम्रो अरुणवुत बभ्रुः सुमङ्गलः ये चेमागं रुद्रा अवितो दिक्षु श्रिताः सहस्रसो वैशागं हेडयीमहे असो यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृसन्नदृसन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयाति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ध्यां याश्च ते हस्त इषवः पराथा बगवो वपा अवतत्यदनुस्त्वगं सहस्राक्षसथेषु दे निसीर्य सल्यानां मुखासिवो नः सुमना भव विज्यं दनुः कपर्धिनो विसल्यो भाणवाङ्मुता अनेसन्नस्येषव आबुरस्य निषङ्गतिः या ते हेतिर्मीडुष्टमहस्ते बभूव ते दनुः तयास्मान् विश्वतस्त्वमक्ष्म्यया परिम्भुजा नमस्ते अस्त्वायुधायान तथाय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने भरिधे धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्थवारे अस्मिन्निदेहितं सम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पतीनां पतये नमो नमो भप्लुसाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूतायाहन्त्याय वनानां पतये नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमः उच्छैर्घोषायाख्रन्दये ते पथीनां पतये नमो नमः कृत्स्नवीथाय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आभ्यादिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषु धीमते तस्कराणां पतये नमो नमः वंचते परिवंचते स्थायूनां पतये नमो नमः निचेरवे परिचरायारण्यानां पतये नमो नमः सृखाविभ्यो जिगाघं सद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्भानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयुच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमो सद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठभ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो स्वपतिभ्यश्च वो नमः
नम आभ्यादिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्तृगंहतीभ्यश्च वो नमो नमो घृत्सेभ्यो घृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतिभ्यश्च वो नमो नमो रतेभ्यो रतपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो समस्तक्षभ्यो रतखारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषाधेभ्यश्च वो नमो नमः इषुकृद्भ्यो दन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च स्थितिकण्ठाय च नमः कपर्धिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च सिपिविष्टाय च नमो मीडुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आसवे चाजिराय च नमः शीघ्रियाय च सीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्तोत्रसाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च गल्भाय च नमो जगन्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नमः आसुषेणाय च सुरथाय च नमः सूराय च वबन्धिते च नमो वर्मिणे च वरूधिने च नमो भिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमुसाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे च शुधिमते च नमस्तीक्ष्णेशवे छायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च फत्याय च नमः काट्याय च नीप्याय च नमः सूध्याय च सरस्याय च नमो नाध्याय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईद्रियाय च तप्त्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः सङ्घाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः सम्भवे च मयोभवे च नमः संखराय च मयस्खराय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च कुल्याय च नमः पार्याय च वार्याय च
नमः प्रतरणाय च चोत्तरणाय च नमः आतार्य च चालाध्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिण्याय च प्रपद्याय च नमः किगिंसिलाय च क्षयणाय च नमः कपर्धिने च पुलस्तये च नमो घोष्ट्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्टाय च नमो हृदयाय च निवेष्ट्याय च नमः पागवंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च ध्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्ण्याय च पर्णसद्ध्याय च नमो फगुरमाणाय चाभिघ्नते च नम आखिदते च प्रखिदते च नमो किरिखेभ्यो देवानाघं हृदयेभ्यो नमो वीक्षिणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमिवत्केभ्यः द्रापे अन्धःसस्पते दरिद्रन्नीललोहित येषां पुरुषाणामेषां पशूनां माभेर्मारोमा येषां किञ्चनाममत् या ते रुद्रशिवा तनुः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागं रुद्राय तवसे कपर्धिने क्षयद्वीराय प्रवरामहे मतिं यथा नः समसद्विपदे चतुष्पदे विश्वं पुष्टं घ्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनोमयस्कृधि क्षयद्वीराय नमसाभिधेमते यच्चं च योश्च मनुरायसे पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुत मानो अर्भकं मानवुक्षं तमुत मानवुक्षितं मानो वदिः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषी मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो भदीर्हविष्मन्तो नमसाभिधेमते आरात्ते घोघ्नवुत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यता च नः सर्म यच्छद्विबर्हा स्तुहि श्रुतं घर्तसदं युवानं मृगन्न भीममुपहन्तु मुघ्रं मृडाचरित्रे रुद्रस्तवानो अन्यं ते अस्मिन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परितेष्वस्य दुर्मतिरघायोः अवस्तिरामगवद्भ्यस्तनुष्वमीड्वस्तोखाय तनयाय मृडया मीडुष्टम शिवमत शिवो नः सुमना भव परमे वृक्ष आयुधन्निदाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरदविलोहित नमस्ते अस्तु भगवा यास्ते सहस्रगं हेतयोऽन्यमस्मन्निपपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगः पराचीनमुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषाङ्गं सहस्रयोजने वदन्वानि धन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवासिति कण्ठा सर्वा अधः क्षमाचराः नीलग्रीवासिति कण्ठादिविगं रुद्रावुपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानाम् अधिपतयो विसिकासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान्
ये पथां पतिरक्षय ऐलभृदायभ्युदः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एवं तश्च भूयगंसश्च दिशो रुद्रावितस्तिरे तेषागं सहस्रयोजने भदन्वानि धन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेऽयं विष्मो यश्च नोद्वेष्टितं वोझं दधामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नो यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टिः यः स्विषुः सुदन्भायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहे मनसाय रुद्रं नमोभिर्देवमसुरं ध्रुवस्य अयं मे हस्तो भगवानयं मे भगवत्तरः अयं मे विश्वभेषजो यगं शिवाभिमर्शनः ये ते सहस्रमयुतं पासा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा प्राणानां घ्रन्दिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवोम् ॐ शान्तिः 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 रुद्रनमकं सम्पूर्णं रुद्रचमकम् ॐ अग्ना विष्णो सजोषसे मा वर्धन्तु वां गिरः द्युम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ध्यानश्च मे सुश्च मे चित्तञ्च महादीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे फलं च म ओजश्च मे सहसश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे सर्म च मे वर्म च मे घानि च मे स्थानि च मे परुगिंषि च मे शरीराणि च मे जैष्ट्यं च म आधिपत्यं च मे मनुश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वश्मा च मे ध्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्छ मे धनं च मे वसश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च म रुद्धं च म रुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे सं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे प्रसूश्च मे क्षीरं च मे लयश्च म ऋतं च मे मृतं च मे यक्ष्मं च मे नाम यच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे सूषा च मे सुदिनं च मे
ऊर्क्ष मे सूनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च मे औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णञ्च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मेऽन्नं च मे क्षुक् मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मेणवश्च मे श्यामकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरियश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मेऽग्निश्च म आपश्च मे विरुदश्च म ओषधयश्च मे कृष्णपच्यं च मे कृष्णपच्यं च मे घ्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पं तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्मं च मे शक्तिश्च मे अर्थश्च मयेवश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे स्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मुहूर्ता च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे धाभ्यश्च मेऽधिपतिश्च म उपाङ्गसुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धी च म आघ्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे त्रिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे महेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्निवतश्च मे हारियोजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सृचश्च मे चमसाश्च मे घ्रावाणश्च मे स्वरवश्च म उपरवाश्च मे दिशवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृच्च म आदवनीयश्च म आग्निध्रं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडासाश्च मे पचताश्च मे भभृतश्च मे स्वगाखाराश्च मे अग्निश्च मे गर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे सक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पं ताम्रुक् मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च म ऋतुश्च मे व्रतं च मे होरात्रयोर्धृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रविश्च मे त्रवी च मे धित्यवाक्ष मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवित्सच्च मे त्रिवत्सा च मे तुर्यवाक्ष मे तुर्यौही च मे षष्ठवाक्ष मे षष्ठौही च म उक्षा च मे वसा च म वृषभश्च मे वेहच्च मे नड्भाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम्
अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोतं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे त्रिशश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मेऽष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मेऽष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मेऽष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्चुवश्च मूर्धा च व्यस्नियश्चान्त्यायनश्चान्तश्च भौवनश्च भुवनश्चाधिपतिश्च ॐ इडा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुग्धामदानि सगुंसिषद्विश्वे देवा सूक्तवाच पृथिवीमातर्मामहिगुंसीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधु वदिष्यामि मधुमतीं देवेभ्यो वाचमुद्ध्यासगं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु सौभायै पितरोऽनुमदन्तु ॐ शान्तिः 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 रुद्रचमकं सम्पूर्णम्।